श्रीगुरुभ्यो नमः। हरिः ओम्। जयत्यजो क्षीणसुखात्मबिम्बः श्वैश्वर्यकान्तिप्रततः सदोदितः स्वभक्तसन्तापदुरिष्टहन्ता रामावतारो हरिरीशचन्द्रमाः। सभायां विराजमानान् अध्यक्षान् नमस्कृत्य मम गुरुचरणान् अपि प्रणम्य संक्षेपरामायणस्य 50 श्लोकादारभ्य 70 श्लोक पर्यन्तम् अहं सिद्धः अस्मि। भवन्तः सिद्धः अस्मि। भवन्तः एते श्लोकाः आदिशत् श्लोकस्य अनुवादम्। एवं वा? श्लोकं संख्यां वक्तुं संख्यां वदामि। 54 श्लोकं भवति। 54 श्लोकाः। सूचनां कर्तव्यं। श्लोकस्य पदान् आदिमन्तः राघवश्लोकसन्तप्तो। अत्र पूर्वस्य पदस्य अन्वयः अस्ति। तदारभ्य वदतु। गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीं राघवशोकसन्तप्तो विललापाकुलेन्द्रियः। पदच्छेदः। गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीं राघवः शोकसन्तप्तः विललाप आकुलेन्द्रियः। गृध्रं च मध्ये परसवर्णसन्धिः वर्तते। निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीं राघवः शोकसन्तप्तः मध्ये विसर्गसन्धिः सामान्यनियमानुसारेण। शोकसन्तप्तः विललाप मध्ये विसर्गसन्धिः ओकारादेशः। विललाप आकुलेन्द्रियः मध्ये सवर्णदीर्घः सन्धिः वर्तते। पदस्वरूपाणि। गृध्रम् अकारान्तपुल्लिङ्ग द्वितीयाविभक्ति एकवचनं। च इति अव्ययं। निहतं हनहिंसागत्योः धातोः नि उपसर्गपूर्वकात् हनहिंसागत्योः धातोः तप्रत्ययान्तशब्दः। अकारान्तपुल्लिङ्ग द्वितीयाविभक्ति एकवचनं। दृष्ट्वा दृशन् प्रेक्षणे धातोः त्वान्तम् अव्ययम्। हृतां हृंहरणे धातोः तप्रत्ययान्तशब्दः। आकारान्तस्त्रीलिङ्ग द्वितीयाविभक्ति एकवचनं। श्रुत्वा श्रूश्रवणे धातोः त्वान्तम् अव्ययम्। च इति अव्ययम्। मैथिलीम् ईकारान्तस्त्रीलिङ्ग द्वितीयाविभक्ति एकवचनं। राघवः अकारान्तपुल्लिङ्ग प्रथमाविभक्ति एकवचनं। शोकसन्तप्तः अकारान्तपुल्लिङ्ग प्रथमाविभक्ति एकवचनं। तप संतापे धातोः तप्रत्ययान्तशब्दः सन्तप्तः। शोकेन सन्तप्तः शोकसन्तप्तः। विललाप लप व्यक्तायां वाची धातोः लिट्लकारस्य प्रथमपुरुषे एकवचनं। विललाप विलेपतुः विलेपुः। आकुलेन्द्रियः अकारान्तपुल्लिङ्ग प्रथमाविभक्ति एकवचनं। आकुलानि इन्द्रियाणि यस्य सः आकुलेन्द्रियः। तात्पर्यं वदामि। रावणः वैदेहीं हृत्वा पुष्पकविमाने लङ्कां गच्छति स्म। तदा जटायुः रावणम् आक्रमितवान्। तस्मिन् समये रावणः जटायुषः पक्षं छिन्नति। तत्र उपस्थितदैत्यान् अपि अनेन कायेन हतवान्। महापर्वतसन्निभं विग्रहवाक्यं वदति। महाञ्चासो पर्वतश्च महापर्वतः महापर्वतेन सन्निभः महापर्वतसन्निभः तं महापर्वतसन्निभम्। ततो गर्जद्धरिवरः सुग्रीवो हेमपिङ्गलः तेन नादेन महता निर्जगाम हरीश्वरः। अग्रिमश्लोकं वदतु। अनुमान्य तदा तारां सुग्रीवेण समागतः
सुग्रीव निजगान च तत्रैनं शरणे केन राघव निजघान चालयति वा भवान् आम् नी उपसर्गपूर्वकात् हनहिंसागत्योः धातोः लिट्लकारस्य प्रथमपुरुषे एकवचनं निजघान निजग्नेतुः निजघ्नतुः निजग्नतुः निजग्नेतु निजग्नुः निजग्नु राघवः विग्रहवाक्यं किम् रघोः रघोः गोत्रापत्यं वा रघोः गोत्रापत्यं पुमान् पुमान् तीर राघवः तदा किं शब्दः वा चर तदा न अव्ययम् अस्ति किं विग्रहवाक्यं कर्तुं शक्यते तदा जगाम किं लिट्लकारस्य प्रथमपुरुषे एकवचनं गमलृगतो धातोः सप्ततिश्लोकः कः सप्ततिश्लोकः ततः सुग्रीववचनाथत्वावालिना माहवे इतः पूर्वं श्लोकः इतः पूर्वश्लोकः अनुमान्य तदा सुग्रीववचना सुग्रीववचना विग्रहवाक्यं किम् सुग्रीवस्य वचनं सुग्रीववचनं तस्मात् सुग्रीववचनात् तत्वा किं शब्दः न अव्ययं वर्तते अनहिंसागत्योः धातोः क्वान्तम् अव्ययम् दिदृक्षुः विग्रहवाक्यम् उक्त्वा कः प्रत्ययः अस्ति इति वदतु दिदृक्षुः अग्रिमश्लोके न न कः तस्य कथं विग्रहः कथं दिदृक्षुः एवम् अग्रिमश्लोके अस्ति तत्र उत्स्मयित्वा इत्यस्ति खलु हा। तत् किम्? उत उपसर्गपूर्वकात् स्मी ईषद्दसने धातोः मिङ् ईशब्द स्मी ईषद्दसने धातोः त्वान्तम् अव्ययम् कथं तत्र तु उपसर्गः अस्ति त्वाप्रत्ययः कथं भवति तदेवं विशेषम् अस्ति आर्षप्रयोगः आशु-